श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अग्निना रजिम् रजिमग्निनाग्निना रजिमश्नवदश्नवद्रजिमग्निनाग्निना रजिमश्नवते रजिमश्नवदश्नवद्रजिम् रजिमश्नवत्पोषम् पोषामश्नवद्रजिम् रजिमश्नवत्पोषम् अश्नवत्पोषम् पोषामश्नवदश्नवत्पोषामेवैव पोषामश्नवदश्नवत्पोषामेव पोषामेवैव पोषम् पोषामेव दिवे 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 दिव एव पोषम् पोषामेव दिवे दिवे एव दिवे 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 दिव एवैव दिवे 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 दिव इति दिवे दिवे यशसं वीरवत्तमं वीरवत्तमं यशसै यशसं वीरवत्तमं वीरवत्तममिति वीरवाते तमम् अग्नेयं यमग्ने ज्ञेयं यज्ञं यज्ञं यमग्ने ज्ञेयं यज्ञं यं यज्ञं यज्ञं यं यं यज्ञमध्वरमध्वरं यज्ञं यं यं यज्ञमध्वरम् यज्ञमध्वरमध्वरं यज्ञं यज्ञमध्वरं विश्वतो विश्वतोध्वरं यज्ञं यज्ञमध्वरं विश्वताः अध्वरं विश्वतो विश्वतोध्वरमध्वरं विश्वतः परिभोः पारिभोर्विश्वतोध्वरमध्वरं विश्वतः परिभोः विश्वतः परिभोः पारिभोर्विश्वतो विश्वतः परिभोरस्यसि परिभोर्विश्वतो विश्वतः परिभोरसि परिभोरस्यसि परिभोः पारिभोरसि परिभोरिति परिभोः असीत्यसि स इदित्ससनिद्देवेषु देवेष्वित्ससनिद्देवेषु इद्देवेषु देवेष्विदिद्देवेषु गच्छति गच्छति देवेष्विदिद्देवेषु गच्छति देवेषु गच्छति गच्छति देवेषु देवेषु गच्छति गच्छतीति गच्छति अग्निर्होता होताग्निरग्निर्होता कविक्रातुः कविक्रातुर्होताग्निरग्निर्होता कविक्रातुः होता कविक्रातुः कविक्रातुर्होता होता कविक्रातुः सत्यः सत्यः कविक्रातुर्होता होता कविक्रातुः सत्यः कविक्रातुः सत्यः सत्यः कविक्रातुः कविक्रातुः सत्यश्चित्रश्रावस्तमश्चित्रश्रावस्तमः सत्यः कविक्रातुः कविक्रातुः सत्यश्चित्रश्रावस्तमः कविक्रातुरिति कविक्रातुः सत्यश्चित्रश्रावस्तमश्चित्रश्रावस्तमः सत्यः सत्यश्चित्रश्रावस्तमः चित्रश्रावस्तम इति चित्रश्रावः तमः देवो देवेभिर्देवेभिर्देवो देवो देवेभिरागामद्गमदा देवेभिर्देवो देवो देवेभिरागामते देवेभिरागामद्गमदा देवेभिर्देवेभिरागामते आगामते गमदिति गमते ॐ शान्तिः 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 हरिः ॐ।